Everyone, six, right? All of you. Good children. Okay, Om 3 times. अथ तृतीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयामिष्टम् अश्रुपूर्णाकृतेशनं विषीदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमेषमुपसंहितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यम् अस्मकमः पार्थ नैतत्त्वय्युपपद्यते। क्षुद्रं हृदय दौर्बल्यम् त्यक्तोत्तिष्ठपरं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजाः वैसूदन। गुरुन् हत्वारि महानुभावान् श्रेयो भोक्तुं वैक्षमपीह लोके। हत्वा कामांस्तु गुरून्यैव भुञ्जीय भोगान् न चैतद्विद्मः प्रपदन्नो गरीयः। यद्वा जयेम यैवानो जयेयुः। यानेव हत्वा न जिजीविषामः ते स्थिताः प्रमुखे धातराष्ट्राः। कारण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसङ्गोचचेताः। यच्छ्रेयस्यानिष्ठितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। न हि प्रपश्यामि महाकुलुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृतं राज्यं सुराणामधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेश गुडाकेशः परन्तप नयोत्सैति गोविन्दम् उपातूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोर्द्वयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्दशोचस्त्वं प्रज्ञावादांश्च भाषसे। गतासु न गतासूश्च न शोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जनानि पाः। न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यते। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत। यं हिनं व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं। विनाशमव्ययस्यास्य
न कश्चित् कर्तुमर्हसि अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत येनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयत्यापः न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः Just the information tomorrow.